नमो नमः। सरल संस्कृत शिक्षणे भवतां स्वागतम्। अधुना वयं वद धातोः विधिलिंग लकार रूपाणि पठामः। वद धातुः व्यक्तायां वाचि इत्यर्थे अस्ति, इत्युक्ते बोलना इति हिंद्यर्थः, टू से इति आंग्लार्थः। आयान्तु रूपाणि पश्यामः। वद धातुः सेट् परस्मैपदम्। वदेत् वदेताम् वदेयुः, वदेह वदेतम् वदेत, वदेयम् वदेव वदेम। अस्माभिः विधिलिङ्गलकार रूपाणि पठितानि। सरलतया संस्कृतं पठितुम् अस्माकं www.learntheeasywaysanskrit.in इति जालपुटम् अनुसरन्तु। अन्यानि रूपाणि पठितुम् अस्माकं YouTube चैनल सब्सक्राइब कुर्वन्तु। पुनर्मिलामः। धन्यवादः।